मम सहकुटुम्बस्य स्वबान्धवस्य सरक्षकस्य आयुर्देहि यशोदेहि श्रियं सौख्यं च देहि मे मम पुत्रान् प्रपौत्रान् प्रपौत्र अंश्च देहि मे तु महासुब्रह्मण्याय नमो नमः। यानि कानि च पापानि जन्मान्तकृतानि च तानि तानि प्रदक्षिणन्ति प्रदक्षिणपदे पदे पापोऽहं पापकर्माहं पापात्मा पापसम्भवा त्राहि मां कृपया देवादेवी शरणागतवत्सला अन्यदा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष जनार्दन। वेदोक्तसुवर्णदिव्यमन्त्रपुष्पाञ्जलिं समर्पयामि। वेदोक्तसुवर्णदिव्यमन्त्रपुष्पाञ्जलिं समर्पयामि। सर्पेभ्यो हवितष्टुदष्टम् आश्लेषा येषा मृजञ्च चेतः ये अन्तरिक्षं पृथिवीं क्षयन्ते तेन सर्पासो हवमाकमिष्ठाः ये रोचने सूर्यस्यापि सर्पाः ये दीपं देवीमुरसञ्चरन्ति येषामाश्लेषा अनियन्ति कामं तेभ्यः सर्पेभ्यो मधुमज्जुहोमि। नमोऽस्तु सर्पेभ्यो जयकेजः पृथिवीमनो ये अन्तरिक्षे देवतेभ्यः सर्पेभ्यो नमो नमः।